कर्माणां भक्तानां भूरि मङ्गलमुत्तमाङ्गदेवना जपाया पण्डितानां च सेवना पूजा च पूजनीयानां एतां मङ्गलमुत्तमाम्बतिरूपदेव उद्देजगत पुण्यदात्तमापणिनिजेतां मङ्गलमुत्त बाहुदत्याञ्च विश्वाञ्च विनयोज सुदीक्षितो सुभाविता जया वाचा एतां मङ्गलमुत्त माता पितुः पक्षाणां पुत्रधारासभङ्गो वनाकुला च कम्मन्ता एतां मङ्गलमुत्त दानाञ्च धर्मचर्या च जातकानां च भङ्गो वनवाञ्चानि कम्मानि एतां मङ्गलमुत्त आरतिरति पापा मद्यपानाद वन्यमो अपवादो च धम्मेषु एतां मङ्गलमुत्त जन्मादो च सन्तुष्टे च कथन्यता काले मङ्गलमुत्तमं कञ्ची च कोवचाद्धता गमनां च दर्शनं कालेन धम्मदाक एतां मङ्गलमुत्तमं तपो च ब्रह्मचर्यां च निब्बानसाक्षिगिरिया च एतां मङ्गलमुत्तमं कुट्टस्य लोकधर्मे चित्ताङ्गासनकम् अतोकां विरजाङ्गे मां एतां मङ्गलमुत्तमं एतादिशानि कत्वाल सम्बत्तमपरा सम्बत्त स्वस्तिं गच्छन्ति तां तेषां मङ्गलमुत्तमं धियानि दभूतानि समागतानि ब्रह्माणि निवान्तरिके साब्देव भूता भुवना भवन्तु अतोऽपि सकाच्च सुनन्तु वा तस्माहि भूतानि सामेत साब्दे नित्तं करोत मानुधियापज दिवाजरतो च हरन्ति ये वरिं तस्माहि ने रक्षत अप्रमत्तायं किञ्चिवि पुरं वा सग्गे सुहायं रतनं प्रणीतं ननो समं अस्ति तथागतेन इदम्पि बुद्धे रतनं प्रणीतं एतेन सख्येन सुवात्यो सुखयं विरागं अमतं प्रणी यदाज्जगा सख्यमुनि समाहितो न तेन धम्मेन समाप्तिकि इदम्पि धम्मे रतनं प्रणीतं एतेन सख्येन सुवात्ति यं बुद्धदेष्टो परिवन्नये शुचिन् समाधिमानन्तरिकान्यमा समाधिना तेन समो न विद्यते इदम्पि धम्मे रतनं मणि एतेन सख्येन सुवात्ति होतु ये पुग्गला अष्टवतं भवत्ता चत्वारि किनेया सुगतासलावका एते सुदिन्नानि महाफलानि इदम्पि सङ्गरबनं प्रणीतं एतेन सुवात्ति होतु ये गुप्पयुत्ता मनसादेन निकामिनो गोतमसाधनं ते पत्तिपत्ता अमतं निगह्य लब्धामुदानि द्युतिं गुह्यमा इदम्पि सङ्गे रत्नं प्रणीतं एतेन राज्येन सुवात्ति हो जपिन्दकीलो पतरिन्द्रितो विया चतुर्दिवाते लियसम्प्रतं तदुपमां त्वत्पुरि सम्मदामि यो वर्यसाक्षाणि अवेक्ष्यपात् इदम्पि सङ्गे रतनं प्रणीतं एतेन सत्येन सुवात्ति हो ये अर्यसाक्षाणि विभावयन्ति गम्भीरकण्येन सुदेविता किञ्चापि ते हन्ति पुरात्वमात्ता न ते भवान् अर्थमङ्गादियन्ति इदम्पि सङ्गे रतनं एतेन सत्येन सुवात्ति हो दुर्गावक्वदक्वन सम्प्रदाय तयास्तु धम्मा जयिता भवान् सत्ताय दिप्तिरितिकीर्तिकं च वीरब्धतं वापि यदस्ति किञ्चि चतुरपाये चवित्त सजालितानानि अबभो कातुं इदम्पि सङ्गे रतनं प्रणीतं एतेन सत्येन किञ्चापि लोकं मं करोति पापकं कायेन वाचा उदचेतसा वामबभो रोदस्वपतिजादाय अबभता दिष्टपदस्व उत्ता इदम्पि सङ्गे रतनं ध्वनि एतेन सत्येन सुवात्ति होतु वनप्पकुण्डे यथा बुद्धिदङ्गे निम्मानमादे पटमन्ये
සතුපමං ධම්ම වරං අදේසයි නිබ්බාන ගාමින් පරමං හිතාය නිදාම්පි බුද්ධේ රතනං බණි හේතේන රක්ෂේන සුවක්ති හෝතු වරෝ වරඤ්ඤෝ වරදෝ වරහරෝ අනුත්තරෝ ධම්ම වරං ඉදාම්පි